नारायणीयं दशकमेटिन् जातस्य ध्रुवकुल एव तुङ्गकीर्तेः अङ्गस्य व्यजनिसुदस् सवे नमा तद्दोषव्यदितमधिस्सराजवर्यः त्वत्पादेविहितमना वनं कदोऽभूत् पाबो भीषितिदलबालनाय वेनः पौरात्यैरुपनिहित कठोरवीर्यः सर्वेभ्यो निजफलं एव सम्प्रशंसन् गोचक्रेतवयजनान् ययं न्यरौत्सीत् सम्प्राप्ते हितकदनाय ताभसौखे मत्तोऽन्यो भुवनपदिर्न कश्चनेति त्वन्निन्दावचनपरो मुनीश्वरैस्तैः शलबदशाम शलभदशाम् तन्नाशात्कलजन नः तन्नाशात्कलजनभीरुकैर्मुनीन्त्रैः तन्मात्रा चिरपरि रक्षिते तदङ्गे त्यक्तागे गे परिमतितात् अदोरुदण्डात् दोर्दण्डे परिमतिते त्वमाविरासीः सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा विख्यादः प्रदुरिति ताबसोपदिष्टैः सुदात्यैः परिणुत पावि वेनार्त्याकबलित वेनार्त्याकबलितसम्पदं धरित्रीम् आक्रान्तं निजतनुषा समामकार्षीः भूयस्तां निजकुलमुख्यवत्सयुक्तैः देवात्यै समुचित चारुभाजनेषु अन्नादीन्यपि लशितानि यानि तानि स्वच्छन्दं सुरपितनुम् अदूदहस्त्वं आत्मानं यजति मगैस् त्वयि आरप्ते शततम वाजिमेतयागे स्पर्धालुषदमगयेत्यनीचवेषो हृत्वाश्वं तव तनयात् पराजितोऽभूत् देवेन्द्रं मुहुरिति वाजिनं हरन्तं वह्नौ तं मुनिवर मण्डले जुहूषौ वृत्ताने कमलभवे तो समाप्तौ साक्षात्त्वं मधुरिपुमैक्षदा स्वयं स्वम् तद्दत्तं वरमुपलभ्य भक्तिमेकां गङ्गान्ते विहितपद कदापि देव सत्रस्तं मुनिनिवहं हितानिशंसन् ऐक्षिष्टाशनकमुकान् पुरस्तात् विज्ञानं सनग तदा नः स्वात्मानं स्वयमगमो वनान्तसेवी तत्तातृक्मृदुवपुरीश सत्वरं मे रोकौकं प्रशमय वादके हवासीन् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्दा गोविन्दा